شو بگی؟ Thank you.
ग्रीष्मो हेमन्त उतनो वसन्त शरद्वर्षासु ऋतन्नो अस्तु तेषाम् ऋतौ नागम् शतचारदानाम् निवासये शाम्भये श्याम युजवत्सराय परिवत्सराय संवत्सराय गुणदा बृहन्नमः तेषाम् वयकोसु भगौ यज्ञयानाम् ज्योतिकाः श्याम भद्राणस्य यः समनैश्चरे भास्तया वशेन सर्वशैवहित्वा समामयोऽपि गवामिजः सजन् गोमाय तरुवे Subscribe us and press the bell icon for more interesting updates.